शिवं शिवं भजे मंजुनाथं शिवं शिवं दम दम दडम दम दडम दम दडम दम दठक्कानिनाद नवताण्डवाडम्बरं तद्दिम्मि तगदिम्मि दिद्दिम्मि दिमि दिम्मि संगीत साहित्य सुमकमलबम्बरम् ओंकार ह्रींकार श्रींकार ऐंकार मन्त्रबीजाक्षरं मंजुनाथेश्वरं ऋग्वेदमाद्यं यजुर्वेद वेद्यं सामप्रगीतम् अथर्वप्रभातं पुराणेतिहास प्रसिद्धं विशुद्धं प्रपञ्चैकसूत्रं विबुद्धं सुसिद्धं नकारं मकारं सिकारं बकारं यकारं निराकार साकार सारं महाकालं महानीलकण्ठं सुंदरं सौमनाथेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनीपुरमहाकाळेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरं अमरलिंगेश्वरं रामलिंगेश्वरं काश्वरं त्र्यंबकाधीश्वरं नागलिंगेश्वरं श्रीकेशकम् अखिललिंगात्मकम् अग्निसोमात्मकम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अपूर्वम् अखण्डम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अपूर्वम् अखण्डम् धर्मस्थलक्षेत्रपरं ज्योतिम् धर्मस्थलक्षेत्रपरं ज्योतिम् भाग्याय च शान्ताय च शौर्याय च योगाय च भोगाय च कालाय च कान्ताय च रम्याय च गम्याय च ईशाय च श्रीशाय च शर्वाय च सर्वाय च Some moments begin long before the celebration. A touch of sparkle, thoughtful surprise, and smiles that say it all. With Bata, step into sparkle and joy, presenting Brighter Moments collection. This festive season, style begins at ₹799. Bata, make your way. Visit your nearest Bata store. స్పాట్లైన్ నుండి ప్రియదర్శి స్పీకింగ్. ప్రాబ్లమ్స్ ఏమన్నా సరే నాతో షేర్ చేసుకోండి. నాకని బెస్ట్ క్వాలిటీ కావాలి. ఫోన్స్, ఇయర్ ఫోన్స్, యు నో వాట్ ఐ మీన్. బట్ మ్యూజిక్ లో బెస్ట్ క్వాలిటీ ఎక్కడ దొరుకుతుంది? ఇక్కడే ఇప్పుడే దొరుకుతుంది. హై క్వాలిటీ మ్యూజిక్ ఓన్లీ ఆన్ స్పాటిఫై ప్రీమియం. స్పాటిఫై ప్రీమియం? సూపర్ క్వాలిటీ, సూపర్ ఫన్. Enjoy 2x higher quality audio than Spotify free with Spotify Premium. त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् कोटिकन्या महादानं तिलपर्वतकोटयः कालभैरवदर्शनौ प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वर नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा तटाकादि च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्
उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणां तटाकं दशकूपयो यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते